ईश्वराय नमः हरि ओम। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम्। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनश्रृण्वन्नूतिभिः सीदसादनम्। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती। धीनाम वित्र्यवतु। गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ओम्। ओम् उदीरतामवर उत्परा स उन्मध्यमाः पितरः सोम्यासाः। असूय ईयुरवृकारुतज्ञास्तेनो वन्तु पितरो हवेषु। इदं पितृभ्यो नमो अस्त्वद्यये पूर्वा सो यः परा स ईयुः। ये पार्थिवे रजस्या निषत्ता ये वा नूनं सुवृजना सुभिक्षु। आहं पितृन् सुविदत्र अवित्सिनपादं च विक्रमणं च विष्णोः। बर्हिषदो ये स्वधया सुतस्य भजन्त पित्वस्त इहागमिष्ठाः। बर्हिषदः पितर ऊत्या अर्वादिमावो अव्याचकृमाजुषध्वम्। आगता वसाशंत मेनाथा नश्यंयोररपो दधाता। उपहूता पितरः सोम्यासो बर्हिष्येषु निधिषु प्रियेषु। त आगमन्तु त इह श्रुवन्वधि ब्रुवन्तु ते एवं त्वस्मान्। आच्याजानुदक्षिणतो निषद्ये मयि यज्ञमभिकृणीत विश्वे। माहिं शिष्टपितरः केनचिन्नो यद्वागः पुरुषताकरा मा। आसीनासो अरुणीनामुपस्थे रयिन्धत्तदाशुषे मर्त्याया। पुत्रेभ्यः पितरस्तस्य वस्वः प्रयच्छ तत इहोर्जन् दधाता। येनः पूर्वे पितरः सोम्यासो नूहिरेसो ओमपीठं वसिष्ठाः। तेभिर्यमस्सम्राणो हवीं शुषन्नुषद्भिः प्रतिकाममत्तु। येता त्रिशुर्दे वत्राजेहमाना होत्राविदस्तो मतष्टासो अर्कैः। आग्ने याहि सुविदत्रे भिरर्वां सत्यैः कव्यैः पितृभिर्धर्मसद्भिः। ये सत्यासो हविरदो हविष्पा इन्द्रेण देवैः सरथन्दधानाः। आग्ने याहि सहस्रं देववन्दैः परैः पूर्वैः पितृभिर्धर्मसद्भिः। अग्निष्वात्ताः पितर एह गच्छत सदः सदः सदत सुप्रणीतयः। अत्ता हवीं शिप्रयतानि बर्हिष्यथा रयिं सर्ववीरं दधातना। त्वमग्न ईडितो जात वेदो वा ढव्याणि सुरभीणि कृत्वी। प्रादा पितृभ्यस्वधयाते अक्षन्नद्धित्वन्दे एव प्रयता हवींषी। ये चेह पितरो ये च नेहयांश्च विद्मयां कुच न प्रविद्मा। त्वं वे एथयति तेजा आत वेदस्वधाभिर्य
यज्ञं सुकृतं जुषस्व ये अग्निदग्धा ये अनग्निदग्धा मध्ये ए दिवस्वधया आमादयन्ते ते विस्वराडसुनीति मेता यथा वशंतं वं कल्पयस्व। ओम शांति शांति।